निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजे परब्रह्मरूपं गणेशं भजे या कुंदे तु तुषारहारदवला या शुभ्रवस्त्रान्विता या वीणावरगण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभुतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निश्चेश्च जाड्यापः शरीरं सुरूपं तथा वा कणत्रं यशश्चारुचित्रं धनं वेरुतुल्यं शरीरं सुरूपं तथा वा कणत्रं यशश्चारुचित्रं धनं वेरुतुल्यं मनश्चेन लग्नं गुरुरं त्रिपद्मे मनश्चेन लग्नं गुरुरं त्रिपद्मे ततक्किं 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 यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुर्वन्ति दिव्यै सवै एवै सङ्कपदक्रमोपनिषदै कायन्ति यं सामगा ध्यानावस्थितदत्रते रमणसा पश्यन्ति यं योगिनो यस्यान्तं न विनुसुरा सुरगणाः देवाय तस्मै नमः त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सता त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं ममैव देव सर्वे तु सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखपाद् भवेत् ॐ शान्ति शान्ति शान्तिः हरि ओम तत्सत।